नरसिंह जयंती ओम लक्ष्मी नरसिंह स्वामिये नमः। नरसिंह जयंती सुभक्त प्रह्लादस्य रक्षणाय राक्षस राजं हिरण्यकशिपुं च पराजयितुं प्रसिद्धस्य अर्धपुरुषस्य अर्धसिंहरूपस्य भगवान् विष्णुस्य चतुर्दस्य अवतारस्य भगवान् नरसिंहस्य जन्म दिवसम् आचरति। कथायां दुष्टस्य उपरि शुभस्य विजयः, दुष्टस्य उपरि धर्मस्य विजयः प्रकाशित अस्ति। नरसिंह जयंती कथाः। राक्षस राजा हिरण्यकशिपु एकः शक्तिशाली राक्षस राजा आसीत्, यस्य ब्रह्मणा वरः प्राप्तः आसीत्, येन सः प्रायः अजेयः अभवत्। सः मनुष्येन, पशूनां, देवता वा मृत्युरहितः आसीत्। दिवा रात्रौ अन्तः बहिः वा मारयितुं न शक्नोति स्म। प्रह्लादस्य भक्तिः। हिरण्यकशिपुस्य पुत्रः प्रह्लाद भगवतः विष्णुस्य भक्तः अनुयायी आसीत्। तस्य श्रद्धायाः कारणात् मित्रा पीडितः आसीत्। हिरण्यकशिपु कोपः। प्रह्लादस्य भक्त्या कुतः हिरण्यकशिपुः पुत्रस्य वधार्थ विविधान् उपायान् प्रयतितवान्, परन्तु प्रह्लादस्य श्रद्धा दृढा एव अभवत्। सः विष्णुना सहितः अभवत्। नरसिंहस्य अवतारः। कुण्ठितः हिरण्यकशिपुः प्रह्लादं विष्णुशक्तिं सिद्धयितुम् आह्वानं दत्तवान्। यदा हिरण्यकशिपुः क्रोधेन स्तम्भं भग्नवान्, तदा भगवान् विष्णुः स्तम्भात् नरसिंहरूपेण भयङ्करः अर्धपुरुषः अर्धसिंहः अवतारः निर्गतवान्। विजयः। भगवान् नरसिंह द्वारे सत्याकाले अहोरात्रो कालः हिरण्यकशिपुं स्वस्य वरस्य सर्वाणि श्रद्धा अवहेलयन् हतः। अनेन कर्मणा शुभस्य अशुभस्य विजयः भक्तिशक्तिः य प्रदर्शिता। तदनन्तरः प्रह्लादस्य समीपं नरसिंहस्य क्रोधः शान्तः अभवत्। ततः सः रक्षः इति पूज्यः अभवत्। नरसिंह जयंती का महत्वः। दुष्टस्य उपरि शुभस्य विजयः। नरसिंह जयंती कदा अशुभस्य उपरि शुभस्य विजयस्य श्रद्धायाः भक्तिश्च च महत्वश्च च सशक्तं स्मरणं करोति। रक्षणं समृद्धिश्च। भगवान् नरसिंह रक्षकत्वेन पूज्यः। स्वभक्तानाम् आशीर्वादं समृद्धि च ददाति इति विश्वासः अस्ति। भक्ति पर्वः। नरसिंह जयंती भगवतः नरसिंहस्य सम्मानार्थः महता भक्त्या उपवासेन संस्कारेण च आचर्यते। ओम लक्ष्मी नरसिंह स्वामिये नमः। ओम लक्ष्मी नरसिंह स्वामिये नमः। ओम लक्ष्मी नरसिंह स्वामिये